ॐ ऐं ह्रीं क्लीं जमुनाविच्छेदं दुर्गायै सरस्वती अम्बिकायै नमो नमः। विद्युद्दामसप्रभां रघुपतिं स्कन्दस्थितां भीषणां कन्याभिः करवालखेटविलसद्दस्ताभिरासेवितां हस्तैर्जगरालिखेट विशिखाचापं गुणं तर्जनीं बिभ्राणामललात्मके सुधरा दुर्गात्रिनेत्रां भजे। આજે આઠમ ચૈત્રી સુદ આઠમ 2025 આજે 5મી તારીખ એપ્રિલ 2025ના દિવસ શનિવારે આઠમ છે। આઠમે આજે માતાજીની સજાઈ આપની સમક્ષ દર્શન કરવા મૂક્યા છે અને હું ચોથો પાઠ આજે વાંચી રહ્યો છું। ચોથો પાઠ સરળ હોવાથી જલ્દી અને સારી રીતે બોલી શકાય એવો છે। તો ઓમ માતાજીનું ધ્યાન કરીશું। કાલા બ્રાહ્મા કટાક્ષૈરયુકુલ ભયદા મૌલેન્દુ મૌલિ વંદેન્દુ રેખા શંખમ ચક્ર કૃપાણમ ત્રિશિખમપि કરૈરુદ્રહંત્રે ત્રિનેત્રાં સિંહ સ્કંદાदिरूढा ત્રિભુવનમખિलं તેજસા પૂરયन्ति। ध्याये दुर्गा जपाखं त्रिदश परिवृता सेविता सिद्धकामयीं। ओम अंबिकाय नमः। सिद्धकामय कामेश्वरी दिव्ये नमः। ऋषिर्वाच सक्रादय सुरगणानि यते दिवीर्ये तस्मिन् दुरात्मनीश्वरारि बले च देव्या तां तोष्ठवो प्रणनां रसिरोधरा सा वाग्विपहत पुलकोद्गमचारुदेहा देव्यायया तदमिदं जगदात्मसाख्या निशेषदेवगणसाक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहसि पूज्या भक्तानतात्मविदधातु शुभानिशानं यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरशनैवाक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नासाय च सुभयसमतिं करोतु यासि स्वयं सुकृतना भवने स्वलक्ष्मी पापात्मना कृततया हृदये सुबुद्धि सद्दा सता कुलजना प्रभवस्य लज्जा तां तानतास्म विपरिपालय देवी विश्वं किं वर्णयाम मतवरूपचिन्तमे तत् किं चातिवीर्यमसुरक्षरकारि भूरि किं चाहे सुचरितानि चारितानि तवाद्भुतानि सर्वेषु देवसुरदेवगणादिकेषु हेतु समस्त जगता त्रिगुणाविदोषै नग्नायसे हरिरादिव्यपारा सर्वाशयाखिलमिदं जगदंसभूत मव्याकृता हि परमा प्रकृति स्वमाद्या यस्या समस्त सुता समुदीर्णेन तृप्तिं ब्रह्मन्तु सकलेषु मखेषु देवी स्वाहा शिवै त्रिदुगणस्य च तृप्तिहेतु रुचार्यसेतु मतै सदा च या मुक्ति हेतुरविचिन्त्य महाव्रतात् मभ्यसते सुनियतेन्द्र त्वत्सारै मोक्षार्थिभिर्मुनिभिरेस्तसमसदोषै विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्गजुषा निधान मुद्गीतरम्य पटपादपटाद साम्नां देवी त्रयी भगवती भवभावनाय वार्तासि सर्वजगता परमादिहन्त्रे मेधासि देवी विदिताखिल शास्त्रसारा दुर्गासि दुर्गभवसाकरनौरसङ्गा श्रीकैटभारिहृदयेकगदादिवासा गौरी तमेव शशिमौलिकृता प्रतिष्ठा ईषत्सहा सममलं परिपूर्णचन्द्र बिम्बानुकारी कनकोत्तमकान्तिकातम् अत्यद्भुतं प्रहतमातरुषा तथापि वक्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकराल मुद्य च सांसदसन्यव्यन्य सद्य प्राणान्मोच महिषस्तदतीव चित्रं कैजीव्यते कुपितां तकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुना यदस्तमेतन् नीतं बलं सविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषा यशासि न च सिद्धति बन्धुवर्ग धन्यासवेव निवृता दृत्यधारा
एषा सदा विधेदा भवति प्रसन्ना धर्माणि देवी सकलानि स देवी कर्माणि नत्यादिनं प्रतिदं सुकृति करोति सर्गं प्रयान्ति ततो भवति प्रसादा लोकत्रयेऽपि फलदाननु देवी दीन दुर्गे स्वता हर्षितिं शेषजन्तु स्वस्तै स्वता मतिमतिं सुभादरासि दारिद्र्य दुःख भयानि कात्वरन्या सर्वोपकार करणाय सदा चित्ता एपि रतै जगदुपैति सुखं तदैति कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नोन्महितान्यन्ति देवी द्रष्टैव किं न भवति प्रकरोति भस्म सर्वासुरा ननिसुयत् प्रणोसि शस्त्रं लोकान् प्रयान्तु रिपोऽपि शस्त्रभूता इत्थं मतिर्भवति तेषु साधि खड़ग प्रभानि करवीस्मरणै ततोऽग्रे स्थूलाग्रगान्धि निवनेन दशोऽसुराण यन्यागता विलयन्दिन्दुखण्ड योग्याननं तवैलोत्कथात् दुर्वत्वात् समनं तव देवी शीलं रूपं तथैतदविचिन्तवतुन्यवन्नि वीर्यं च अन्तुरतदेव पराक्रमाण वैरीसुपि प्रकटितयुध्यातयुत्थं येनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकारित्यारिकृत चित्तेत्कपासनो हमर निष्ठुरधातरस्त्वा तवे देवी वरदेवो न त्रैलोक्यमे तदर्किलं रिपुनाशनेन क्रान्तं तया समरमूर्धनि तेऽपि यत्वा नीतादियं रिपुगणभयमप्यपास मस्माकमोहन सुरारि भवन् नमस्ते सुलेन पायि नो देवी पायि खड्गेन चामिके घंटासन पायि चापद्यानि सनेज प्राच्या रक्ष प्रतिजाते चंडिके रक्ष दक्षिणे ब्राह्मणनात्मशूलस्य उत्तरस्य तदेश सौम्यानि यानि रूपाणि त्रैलोक्य वेदिते यानि चात्यन घोराणि त्रैरक्ष्मा खस्तदावं खडग स्फुर्गलादिनि यानि दासन्ति मे करपल्लव संगीनि तैरस्मान् रक्ष सर्वदा ऋषिर्वाच एवं सुतासुरदेहि कुसुमै नन्दोभे अर्चिता जगता धातिता गन्धानुलेपैः भक्त्या समस्तैः त्रिदिशैः दिव्यैः धूपैः सुदुविधा प्राप्ता सुखी संस्थान् स्मृतान् सुरान् देव्युवाच विहितातीरसासरे यदस्वत्वो विहञ्चितं देवाऊचु भगवत्या कृतं न किञ्चित् वदिष्यति अदं निदधसु अस्माकं महिषासु यदि चापि वरदेवी अस्माकं महेश संस्कृता तं न हिंसेता परमापदस्य मर्त्य शांतो संतामलानां तस्य वित्तर्दीभोय धन्दारि समदां वृद्धे सत्पसनाद भयदासुरामि ऋषिर्वाच इति प्रसादिता देवी जगतोऽर्थे तथा गुणं तथेत्युक्ता भद्रकाली बभुवान्तरितानुपा इत्येतत् कथितमुपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयितैः पुनश्च गौरी धिया सा समुद्भूता यथावत् वधाय दुष्टदैताना तथा सुम्भनि सुम्भ रक्षणाय च लोकाना देवानां मुक्वाणि तत्शृणुस्व महाकथं यथावत् कथामि ओम जय जय श्री मार्कंडे पुराणे श्रावण मनोदरी महात्म्य सक्रादय सुति नाम चतुर्थो अध्याय श्री जगदम्बार्पण दुर्गा देव्यै नमः स्वयं ह्रीं देव चामुण्डाय महाकाली महालक्ष्मी मां सरस्वती ते त्रिगुणात्म स्वरूपिणी देव्यै अर्पणमस्तु शुभं भवतु इदं नमः ओम या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्मै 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 नमः हे जगदंबिका सक्रादय સ્તુતિ તું સૌનું કલ્યાણ કરજે અને આજે આજના આઠમના દિવસે આ પાઠ તને અર્પણ કરું છું ઓ શુભમ ભવતુ કલ્યાણમ ભવતોમ ધૌ શાંતિરંતરિક્ષ શાંતિરાપ શાંતિરોખદે શાંતિ વનસ્પતે શાંતિ સર્વગુણ શાંતિ સર્વ અરિષ્ટ સુશાંતિર્ભવતુ ઓમ દેવી સૌભાગ્ય આરોગ્યમ દેવી પરમ સુખ રૂપમ દેહી જયમ દેહી યશો દેહી દિશો જય વિદ્યાવંતમ યશવંત લક્ષ્મીવંતમ જન્મ કુરુ રૂપમ દેહી જયમ દેહી યશો દેહી દિશો જય ઓમ ह्रीं क्लीं चामुण्डाय